नमस्ते मित्राणि, अहम् अग्रावत् किरणकुमारः अस्मि। भवतां सर्वेषां मम माई स्टूडेंट्स एजुकेशन नामक यूट्यूब चैनल मध्ये हार्दं स्वागतं करोमि। मित्राणि, अद्य वयं बालतोषिणी इति रम्यपुस्तकं पठिष्यामः। कृपया मम चैनलम् अवश्यं सब्स्क्राइब कुर्वन्तु। यदि एषः वीडियो रोचते तर्हि कमेंट द्वारा अनुभवम् अवश्यं सूचयन्तु। धन्यवादः। उदाहरणं पश्यतु, वाक्यं लिखतु। रामः पिता दशरथः। उदाहरणमस्ति रामस्य पिता दशरथः। कृष्णः पिता वसुदेवः। वाक्यं भविष्यति कृष्णस्य पिता वसुदेवः। गणेशः पिता महेश्वरः। वाक्यं भविष्यति गणेशस्य पिता महेश्वरः। शब्दाः सन्ति अर्जुनः पिता पाण्डुराजः। वाक्यं भविष्यति अर्जुनस्य पिता पाण्डुराजः। लवः पिता रामः। वाक्यं भविष्यति लवस्य पिता रामः। मेघनादः पिता रावणः। वाक्यं भविष्यति मेघनादस्य पिता रावणः। उदाहरणं पश्यतु, वाक्यं लिखतु। शब्दाः सन्ति दशरथः पुत्रः रामः। उदाहरणं दशरथस्य पुत्रः रामः। तदनुसारं शब्दाः सन्ति वसुदेवः पुत्रः कृष्णः। वाक्यं भविष्यति वसुदेवस्य पुत्रः कृष्णः। महेश्वरः पुत्रः गणेशः। वाक्यं महेश्वरस्य पुत्रः गणेशः। पाण्डुराजः पुत्रः अर्जुनः। वाक्यं पाण्डुराजस्य पुत्रः अर्जुनः। रामः पुत्रः लवः। वाक्यं भविष्यति रामस्य पुत्रः लवः। रावणः पुत्रः मेघनादः। वाक्यं भविष्यति रावणस्य पुत्रः मेघनादः। उदाहरणं पश्यतु, वाक्यं लिखतु। शब्दाः परशुरामः शिष्यः कर्णः। उदाहरणमस्ति परशुरामस्य शिष्यः कर्णः। तदनुसारं वयं वाक्यं रचयामः। द्रोणाचार्यः शिष्यः एकलव्यः। वाक्यं भविष्यति द्रोणाचार्यस्य शिष्यः एकलव्यः। रामकृष्णः शिष्यः विवेकानन्दः। वाक्यं रामकृष्णस्य शिष्यः विवेकानन्दः। वसिष्ठः शिष्यः रामः। वाक्यं वसिष्ठस्य शिष्यः रामः इति भविष्यति। आदिशङ्करः शिष्यः पद्मपादः। आदिशङ्करस्य शिष्यः पद्मपादः। उदाहरणं पश्यतु, वाक्यं लिखतु। कर्णः गुरुः परशुरामः। उदाहरणमस्ति कर्णस्य गुरुः परशुरामः। शब्दाः सन्ति एकलव्यः गुरुः द्रोणाचार्यः। वाक्यः भविष्यति एकलव्यस्य गुरुः द्रोणाचार्यः। विवेकानन्दः गुरुः रामकृष्णः। वाक्य भविष्यति विवेकानन्दस्य गुरुः रामकृष्णः। रामः गुरुः वसिष्ठः। वाक्यं भविष्यति रामस्य गुरुः वसिष्ठः। पद्मपादः गुरुः आदिशङ्करः। वाक्यं भविष्यति पद्मपादस्य गुरुः आदिशङ्करः। धन्यवादः मित्राणि। यदि अयं पाठः उपयोगी अभवत् तर्हि कृपया चैनलं सब्स्क्राइब करोतु।
तथा अभिप्रायं कमेण्ट् द्वारा निवेदयतु। पुनरपि शिक्षायाः यात्रायां मिलामः। शुभं भवतु। नमो नमः।